ॐ विष्णु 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 नमः परमात्मने तस्य भारतवर्षे भारतखण्डे आर्यावर्तैकादेशान्तर्गते कलियुगे कलिपता प्रथमचरणे मासानां मासे फाल्गुन मासे शुक्लपक्षे तृतीया यहाँ पर रखना। इदमक्षतं समर्पयामि श्री गणपत्यादि पंचदेवताभ्यो नमः। दादा दादा। ऐसे पंचदेवताभ्यो नमः। इदं पुष्पं समर्पयामि श्री गणपत्यादि पंचदेवताभ्यो नमः। हवामहे वसुमामायाहं जानीकर्णं गन्धपुष्पोदीतां यथा भागं समर्पयामि श्री गणपत्यादि पंचदेवता। फूल रख के प्रणाम करो। कलसा के हाथ रखा कलसा। ओम भूरसी भूमिरसी आदितिरसी विश्वदाया विश्वस्य भूमनास्य गंसी ओम मानस्तोके वो सविता न पानी माजगिरा कलसन मा जाता बच्चे पिंडवा। लोटा से में 3 बेर जल धरा। ओम बर्णासा स्कंदा सजनीतो बर्णासा रीता सदनमासी बर्णासा रीता सदनमासी सर्वधारा पुष्पी पनोरमा दर्भ दक्षिणा सहितं श्री कलश गणेशाय नमः। ओम मालत्याद्मि सुगन्धानि मालत्याद्मि तानि पुष्माल्लं समर्पयामि श्री वरुण शांति कलश गणेश अंबिकाय नमः। अंबिकाय नमः। ओम मनोज्योति ज्योति यज्ञायाम श्री वरुण कलश गणेश देवा प्रांति बाबा अंबिका तुलसी प्रसिद्ध करो प्रणाम करो। ओम नमः। फिर जल लियो। ओम पृथ्वीता धर्ता लोका देवी तो विष्णुना धर्ता पंचधारे मांग देवी पवित्रं कुर्यासनम। अपना बैठल छी तना आसन पर छीट विश्ववेद स्वस्ति नो याष्टनेमि स्वस्ति नो बृहस्पति ददातु विश्यवानो विदवे सुयज्ञया वानो हविषया डग्गमानो स्रक्षसो विश्वेनो देवायावसाग्यं भतया क्रमो देवा भद्रया प्रसन्नाक्षर्विजन सुवासदन्तो देमहे देवीताया दासु सर्वगणितदेवा मध्यारीरि श्यामदिता स पित्र स पुत्र विश्वे देवाय उतारा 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 ये नहीं धर। पंचजन्म देखिए इधर घर हाथ पे देखिए दोनों दोनों इधर देख। स्वदेवा शांति ब्रह्म शांति शांति भवतु। देखिए ये बता का गणपति गंग हवामहे प्रियानंता प्रियपति गंग हवामहे। चलिए हो गया ठीक है घर आए वो में सटन है देखिए। देवासो चतुर्जम प्रश्न वर्णं सर्वे भगवान विष्णु गरुड़ाध्याय। अच्छी बात 5 बार। हो गया ना ये यहाँ पे देख लीजिए इधर देखिए। हाँ